ओम श्री गणेशाय नमः। इदं संक्षिप्तरामायणं संवाचकनामकेन वाक्संश्लेषणतन्त्रेण पठितमस्ति। एषः प्रसङ्गः श्रीमद्वाल्मीकिरामायणे बालकाण्डे प्रथमेषु 4 सर्गेषु अस्ति। श्रीमद्वाल्मीकिरामायणं ओम्। अथ श्रीमद्वाल्मीकिरामायणे बालकाण्डे प्रथमः सर्गः। तपः स्वाध्यायनिरतं तपस्वी वाग्विदां वरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवम्। को निवस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् कः समर्थश्च कश्चैक प्रियदर्शनः आत्मवान् को जितक्रोधं द्युतिमान् को न सूयकः कस्य बिभ्यति देवाश्च जातरोषस्य संयुगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे महर्षे त्वं समर्थोऽसि ज्ञातुमेवं विधं नरं श्रुत्वा चैतत्त्रिलोकज्ञो वाल्मीके नारदोवाच श्रूयतामिति चामन्त्र्य प्रहृष्टो वाक्यमब्रवीत्। बहवो दुर्लभाश्चैव ये त्वया कीर्तिता गुणाः मुने वक्ष्याम्यहं बुद्ध्वातैर्युक्तः श्रूयतां नरः। इक्ष्वाकुवंशप्रभवो रामो नाम जनैः श्रुतः नियतात्मा महावीर्यो द्युतिमान् धीर्तिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलान्वो महाबाहुः कम्बुग्रीवो महाहनुः महोरस्को महेश्वासो गूढजत्रुररिन्दमः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः समः समविभक्ताङ्गः स्निग्धवर्णः प्रतापवान् पीनवक्षः विशालाक्षो लक्ष्मीवान् शुभलक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां च हिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वश्यः समाधिमान् रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता वेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठितः सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमान् प्रतिभानवान् सर्वलोकप्रियः साधुरदीनात्मा विचक्षणः सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैकप्रियदर्शनः स्वच्छ सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवान् इव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशः क्रोधे क्षमया पृथिवी समः धनदेन समस्त्यागे सत्ये धर्म इवापरः तमेवं गुणसम्पन्नं रामं सत्यपराक्रमं ज्येष्ठं श्रेष्ठगुणैर्युक्तं प्रियं दशरथः सुतं यौवराज्येन संयोक्तुमिच्छत्रीत्या महीपतिः तस्याभिषेकसंभारान् दृष्ट्वा भार्याथ कैकेयी पूर्वं दत्तवरा देवी वरमेण मयाचत विवासनं च रामस्य भरतस्याभिषेचनं ससत्यवचनाद्राजा धर्मपाशेन संयतः विवासयामास सुतं रामं दशरथः प्रियं सजगामवनं वीरः प्रतिज्ञामनुपालयन् पितुर्वचननिर्देशात् कैकेय्याः प्रियकारणात् तं व्रजन्तं प्रियो भ्राता लक्ष्मणो नुजगामः स्नेहाद्विनयसम्पन्नः सुमित्रानन्दवर्धनः सर्वलक्षणसम्पन्ना नारीणामुत्तमा वधूः सीताप्यनुगता रामं शशिनं रोहिणी यथा तौरैरनुगतो दूरं पित्रा दशरथेन च शृङ्गवेरपुरे सूतं गङ्गाकूले व्यसर्जयत् ते वनेन वनं गत्वा नदीस्तीर्त्वा बहुदकाः चित्रकूटमनुप्राप्य भरद्वाजस्य शासनात् रम्यमावसथं कृत्वा रममाणावनेत्रयः देवगन्धर्वसङ्काशास्तत्र तेन वसन् सुखम् चित्रकूटं गते रामे पुत्रशोकातुरस्तदा राजा दशरथः स्वर्गं जगाम विलपन् सुतं मृते तु तस्मिन् भरतो वसिष्ठप्रमुखैर्द्विजैः नियुज्यमानो राज्यायनैच्छद्राज्यं महाबलः सजगामवनं वीरो रामपादप्रसादकः पादुके चास्य राज्यायन्यासं दत्त्वा पुनः पुनः निवर्तयामास ततो भरतं भरताग्रजः सकाममनवाप्यैव रामपादानुपस्पृशन् नन्दीग्रामे करणोद्राज्यं रामागमनकाङ्क्षया रामस्तु पुनरालक्ष्य नागरस्य जनस्य च तत्रागमनमेकाग्रे दण्डकान् प्रविवेशः विराधं राक्षसं हत्वा शरभङ्गं ददर्शः सुतीक्ष्णं चाप्यगस्त्यं च अगस्त्यभ्रातरं तथा अगस्त्यवचनाच्चैव जग्राहेन्द्रं शरासनं खड्गं च परमप्रीतस्तूणी चाक्षय सायकौ वसतस्तस्य रामस्य वनेव नच्चरैः सह ऋषयोऽभ्यागमन् सर्वे वधायासुररक्षसाम् तेन तत्रैव वसता जनस्थाननिवासिनी विरूपिता शूर्पणखा राक्षसी कामरूपिणी
ततः शूर्पणखावाक्यादुद्युक्तान् सर्वराक्षसान् खरं त्रिशिरसं चैव दूषणं चैव राक्षसं निजघान्नरणे रामस्तेषां चैव पदानुगान् रक्षसां निहतान्यासन् सहस्राणि चतुर्दश। ततो ज्ञातिवधं श्रुत्वा रावणः क्रोधमूर्छितः सहायं वरयामास मारीचं नाम राक्षसं वार्यमाणः सुबहुशो मारीचेन स रावणः न विरोधो बलवताक्षमो रावणतेन ते अनादृत्य तु तद्वाक्यं रावणः कालचोदितः जगामसः मारीचस्तस्याश्रमपदं तदा तेन मायाविना दूरमप्रवाह्य नृपात्मजौ जहार भार्यां रामस्य गृध्रं हत्वा जटायुषं गृध्रं च निहतं दृष्ट्वा हृतां श्रुत्वा च मैथिलीं राघवः शोकसन्तप्तो विललापाकुलेन्द्रियः ततस्तेनैव शोकेन गृध्रं दग्ध्वा जटायुषं मार्गमाणो वने सीतां राक्षसं ददर्शः कबन्धं नामरूपेण विकृतं घोरदर्शनं तं निहत्य महाबाहुर्ददाह स्वर्गतश्च सः स चास्य कथयामास शबरीं धर्मचारिणीं श्रमणीं धर्मनिपुणामभिगच्छेति राघव सोऽभ्यगच्छन्महातेजः शबरीं शत्रुसूदनः शबर्या पूजितः सम्यग्रामो दशरथात्मजः पम्पातीरे हनुमता संगतो वानरेण हनुमद्वचनाच्चैव सुग्रीवेण समागतः सुग्रीवाय च तत्सर्वं शंसद्रामो महाबलः ततो वानरराजेन वैरानुकथनं प्रति रामायावेदितं सर्वं प्रणयाद्दुःखितेन च वालिनश्च बलं तत्र कथयामास वानरः प्रतिज्ञातं च रामेण तदा वालिवधं प्रति सुग्रीवः शङ्कितश्चासीन् नित्यं वीर्येण राघवे राघवः प्रत्ययार्थं तु दुन्दुभेः कायमुत्तमं पादाङ्गुष्ठेन चिक्षेप्य सम्पूर्णं दशयोजनं बिभेदच्च पुनः सालान् सप्तैकेन महेशूना गिरिं रसातलं चैव जनयन् प्रत्ययं तदा ततः प्रीतमनास्तेन विश्वस्तः सम्राकपिः किष्किन्धां रामसहितो जगामच्च गुहां तदा ततो गर्जद्धरिवरः सुग्रीवो हेमपिङ्गलः तेन नादेन महता निर्जगाम हरीश्वरः ततः सुग्रीववचनाद्धत्वा वालिनं आहवे सुग्रीवमेव तद्राज्ये राघवः प्रत्यपादयेत् सच्च सर्वान् समानीय वानरान् वानरर्षभः दिशः प्रस्थापयामास दिदृक्षुर्जनकात्मजां ततो गृध्रस्य वचनात् सम्पाते हनुमान् बलि शतयोजनविस्तीर्णं पुत्रुवेलवणार्णवम् तत्र लङ्कां समासाद्य पुरीं रावणपालितां ददर्श सीतां ध्यायन्तीमशोकवनिकां गतां निवेदयित्वाभिज्ञानं प्रवृत्तिं च निवेद्य च समाश्वास्य च वैदेहीं मर्दयामास तोरणं पञ्चसेनाग्रगान् हत्वा सप्तमन्त्रिसुतानपि शूरमक्षं च निष्पिष्य ग्रहणं समुपागमत् अस्त्रेणोन्मुहमात्मानं ज्ञात्वा नैतामहाद्वरात् मर्षयन् राक्षसान् वीरो यन्त्रिणस्तान्यदृच्छया ततो दग्ध्वा पुरीं लङ्कामृते सीतां च मैथिलीं रामाय प्रियमाख्यातुं पुनरायान् महाकपिः सोऽभिगम्य महात्मानं कृत्वा रामं प्रदक्षिणं निवेदयदमे आत्मा दृष्टासीतेति तत्त्वतः ततः सुग्रीवसहितो गत्वा तीरं महोदधेः समुद्रं क्षोभयामास शरैरादित्यसन्निभैः दर्शयामास चात्मानं समुद्रः सरितां पतिः समुद्रवचनाच्चैव नलं सेतुमकारयत् तेन गत्वा पुरीं लङ्कां हत्वा रावणमाहवे अभ्यषिञ्चत् स लङ्कायां राक्षसेन्द्रं विभीषणं कर्मणा तेन महता त्रैलोक्यं सचराचरं स देवर्षिगणं तुष्टं राघवस्य महात्मनः तथा परमसन्तुष्टैः पूजितः सर्वदैवतैः कृतकृत्यस्तदा रामो विज्वरः प्रमुमोदः देवताभ्यो वरान् प्राप्य समुत्थाप्य च वानरान् पुष्पकं तत्समारुह्य नन्दीग्रामं तदा नन्दीग्रामे जटां हित्वा भ्रातृभिः सहितोऽनुगः रामः सीताम् अनुप्राप्य राज्यं पुनर्वाप्तवान् प्रहृष्टमुदितो लोकस्तुष्टः पुष्टः सुधार्मिकः निरायमो अरोगश्च दुर्भिक्षभयवर्जितः न पुत्रमरणं केचिद्रक्ष्यन्ति पुरुषाः क्वचित् नार्यश्च विधवा नित्यं भविष्यन्ति पतिव्रताः न वातजं भयं किञ्चिन्नप्सुमज्जन्ति जन्तवः न चाग्रिजं भयं किञ्चिद्यथा कृतयुगे तथा अश्वमेधशतैरिष्ट्वा तथा बहुसुवर्णकैः गवां कोट्ययुतं दत्त्वा विद्वद्भ्यो विधिपूर्वकं राजवंशान् शतगुणान् स्थापयिष्यति राघवः चातुर्वर्ण्यं च लोकेऽस्मिन् स्वे स्वे धर्मेण योक्ष्यति दशवर्षसहस्राणि दशवर्षशतानि च रामो राज्यमुपासित्वा ब्रह्मलोकं गमिष्यति इदं पवित्रं पापघ्नं
रामायणं पुण्यं वेदैश्च सम्मितं यः पठेद् रामचरितं सर्वपापैः प्रमुच्यते एतदाख्यानमायुष्यं पठन् रामायणं नरः सपुत्रपौत्रः सगणः प्रेत्य स्वर्गे महीयते पठन् द्विजो वा वृषभत्वमीयात् स्यात् क्षत्रियो भूमिपतित्वमीयात् वणिज्जनः परण्यफलत्वमीयात् जनश्च शूद्रोऽपि महत्त्वमीयात् इति श्रीमद्वाल्मीकिरामायणे बालकाण्डे प्रथमः सर्गः।